वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा सुप्रसन्ना पाहि अलमेल्मङ्गा समुद्रतनया पाहि अलमेल्मङ्गा सुरेन्द्रनाथं सुरपूजिताङ्घ्रिं श्रीवेङ्कटेशं शरणं प्रपद्ये। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुषारस्रवं देव तन्मूर्त्या शर्करायुधं समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं कमप्याद्यं गुरुं वन्दे कमलागृहमेदिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यः स्वयं पञ्चरात्रस्य कृत्स्नस्य सैषा निष्ठा सनातनी सैषा नारायणी देवी स्थिता नारायणात्मना। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः अस्मत्परमेष्टिगुरुभ्यो नमः। गुरुभ्यश्च तद्गुरुभ्यश्च नमो वाकमदीमहे वृणीमहे च तद्राद्यौ దంపతి జగదాంబతి। అందరూ ఒకసారి స్వామి అమ్మవారికి నమస్కారం చేసుకోండి. మీ తల్లిదండ్రులకు గురువులకు కులదైవానికి అలమేల్మంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి ఒకసారి నమస్కారం చేసుకోండి. అలమేలుమంగ వరద గోవింద గోవింద. ప్రాణాయామ విధానం తెలిస్తే ప్రాణాయామం చేసి సంకల్ప ముద్రలో కూర్చోండి. తెలియని వారు చేతులు జోడించి అమ్మవారిని ప్రార్థించుకోండి. ప్రాణాయామ విధానం தெரிஞ்சால் ప్రాణాయామం பண்ணுங்கோ. ప్రాణాయామం பண்ணிட்டு సంకల్ప ముద్రలో ఉకారంగో. తెలియలేనా కై కూపిటి तायार प्रार्थना பண்ணிకోండి. आप प्राणायाम विधान जानते हैं तो प्राणायाम कीजिए, संकल्प मुद्रा में बैठिए, नहीं तो हाथ जोड़कर माताजी को प्रार्थना कर लो। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नं दिसददं विश्वक्सेनं दमाश्रये। गोविंद गोविंद गोविंद। अद्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराह क्षेत्रे सुवर्णमकरी उत्तरदिग्भागे
पद्मसरोवरी तीर्थ समीपे शुकपुरी अग्रहारे वर्तमाने व्यवहारिकचान्द्रमानेन प्रभवादि षष्टिश्री विजयाभ्युदय नाम संवत्सराणामध्ये मंगलकरपराभवनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतु ज्येष्ठमासे शुक्लपक्षे अष्टम्यां शुभदितौ वासरः वासरस्तु शुभवासरयुक्तायां शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषणं विशिष्टायाम् अस्यां शुभदितौ श्री भगवदाज्ञया भगवत्प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीयपदे पुरुषोत्तमस्य अगणितानेक कल्याण गुणगणैकदानस्य अपार कारुण्य सौशील्य सौहार्द सौंदर्य वात्सल्य ऐश्वर्य महोदये जगद्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवास स्वामिनः प्रीत्यर्थं श्री श्रीनिवासस्य दिव्यमहिष्याः जगत्कारणभूतायाः श्री पद्मावती नायिक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं विशेषतः యజమానస్య గోత్రోద్భవస్య అందరూ మీ గోత్రము మీ పెద్దల పేర్లు మీ భార్య పిల్లల పేర్లు అన్నీ కూడా ఒకసారి స్మరించుకోండి. చెప్పండి. మమ సహ కుటుంబస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुष अर्थ सिद्ध्यर्थम धन कनक वस्तु वाहनान अभिवृद्ध्यर्थम राजद्वारे सर्व कार्यान अनुकूल सिद्ध्यर्थम महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थं విశేషతః మీరు అమ్మవారికి కళ్యాణోత్సవాన్ని ఏదైనా మొక్కుబడితో కానీ లేదా ఏదైనా కోరికతో కానీ చేస్తూ ఉంటే ఆ కోరికను లేదా మొక్కుబడిని చెల్లింపును కానీ ఒకసారి విజ్ఞాపనం చేసుకోండి. நீங்கள் எதனால் இந்த கல்யாணோற்சவத்தை சேவத்தை பண்ணுறீங்களோ அந்த வேண்டுதலையை ஒரு வாடி தாயாருக்கு விஜாபனம் பண்ணுங்க. जिस कामना के लिए आप ये कल्याणोत्सव सेवा कर रही है उस कामना को एक बार विज्ञापन कीजिए. चपंडी मम मनोभीष्ट फल सिद्ध्यर्थम महालक्ष्म्याः परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम श्री अलर्मेल मंगा समेत श्रीनिवास नित्य कल्याण महोत्सवम् आचार्य अनेन सहायेन कारयिष्ये. ఒకసారి స్వామి అమ్మవారికి నమస్కారం చేసుకోండి. అలమేలు మంగ వరద గోవింద గో. ओम नमो वेंकटेशाय. हम सभी देख रहे हैं श्री पद्मावती माता का कल्याणोत्सव तिरचानूर से साक्षात प्रसारण. बहुत ही दिव्य वैभव का ये शुभ दिवस है जिसमें हम सभी भक्त समावेश होकर के माता के इस कल्याणोत्सव के शुभ दर्शन तथा उनको साक्षात कर पा रहे हैं. सभी भक्तगण पद्मोत्पन्न प्रभां देवीं पद्मपत्रायताक्षिणीं श्री वेंकटेश दयतां वंदे कल्याणदायिनीं. हम सभी अम्मावारी तथा स्वामीवारी अर्थात माता पद्मावती और भगवान वेंकटेश्वर के पादचरण कमलारविंदों में प्रार्थना करते हैं कि आप कमल के समान दिव्य कांति वाली, कमल दल के समान विशाल नेत्रों वाली भगवान वेंकटेश्वर की प्रियतमा
तथा समस्त भक्तों को कल्याण प्रदान करने वाली माता पद्मावती, हम सभी भक्तगण आज इस शुभ संदर्भ में, शुभ अवसर में, आपके कल्याणोत्सव के संदर्भ में हम बहुत ही आपके श्री चरणों में विराजमान होकर के इस शुभ कार्य के साक्षीभूत बन रहे हैं। इस प्रकार की दोनों के भगवान वेंकटेश्वर तथा माता पद्मावती के पाद चरण कमलार बिंदों में हम प्रार्थना करते हैं। बहुत ही नित्य कल्याण उत्सव स्तुति देखते हैं तो भगवान और माता दोनों का नित्य कल्याणोत्सव होता है। नित्यं कल्याण रूपेण रममाणां हरिप्रियां भक्तानां मंगलाधारां वंदे पद्मावतीं शुभां। जो प्रतिदिन कल्याण स्वरूप में भगवान के साथ विराजमान रहती हैं, जो भक्तों के मंगल का आधार हैं, ऐसी शुद्ध स्वरूपा, शुभ स्वरूपा पद्मावती माता को हम सभी भक्तगण प्रार्थना करते हैं, प्रणाम करते हैं कि हे मातेश्वरी, हे भगवान, हम भक्तों की जो भी इच्छा है, कामना है, वो आप परिपूर्ण कीजिए। ऐसी ही दृष्टि में ऐसा सोच करके पुरोहितों के द्वारा संकल्प दिलाया गया और संकल्प तन्मे मनः शिव संकल्प मस्तु, जो मेरे मन में विद्यमान है, हे भगवान, हे मातेश्वरी, उसको आप परिपूर्ण कीजिए। इस प्रकार की भावना को रख करके माता के आज नित्य कल्याणोत्सव के संदर्भ में हम देख रहे हैं। बहुत ही नित्य कल्याणोत्सव प्रतिदिन होता है और ये केवल एक उत्सव नहीं है, बल्कि भगवान और भगवती के दिव्य मिलन का नित्य स्मरण है। नित्य कल्याणोत्सव के माध्यम से भगवान भगवती का नित्य स्मरण हम कर रहे हैं। वैष्णवागम पुराण तथा आचार्य परंपरा में भगवान के कल्याण अर्थात विवाह का दर्शन अत्यंत पुण्यदायक माना गया है। जहाँ भगवान का कल्याण होता है वहाँ मंगल ही मंगल होता है। तो हम सभी देख रहे हैं किस प्रकार से वेद विद्वानों ने पुरोहित जी के द्वारा हम सभी को संकल्प दिलाए। संकल्प दिलाने के बाद में आपकी मनोभिष्ट जो कामना है उसकी प्रार्थना करने के लिए बताया गया। और अभी वरुण देवता की पूजा चल रही है। हम देख रहे हैं किस प्रकार से मंगलम भगवान विष्णु मंगलम मधुसूदनः मंगलम पुंडरीकाक्ष मंगलायतनो हरिः। भगवान विष्णु स्वयं मंगल स्वरूप है। अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देवसविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे। वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनवो वीतपृष्ठाः तया मदन्तस्य धमाद्येषु वयज्ञस्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातो वादप्राणेन शिरोमयो भूः या वा पृथिवी वयसापयोभिः तदावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानीरध्येति ऋषभिः सम्भृतकं रसं सर्वगं सपोतमश्नाति सुदितं मातरिश्वनां पावमानीर्यो ऋषभिः सम्भृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं
पावमानी स्वस्य यनीः सुदुघाहि वयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणे श्रमृतगमहितं पावमानीर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्य यनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणे श्रमृतगमहितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं सदोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सु नीतिः सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मां जातवेदामोर्जयन्त्या पुनातु भोद्भवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नास्तुद्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। अस्मन्नोर्जं पर्वते श्रियाणां वादे पर्जन्ये वरुणस्य सुष्मे अभ्यवोषधीभ्यो वनस्पतिभ्यो दिसंहतां तान्नैषमोर्जं धत्तमरुतस्य गुम्नराणाः अस्मग्रस्ते क्षुतमन्ते सुगच्छते यन्विष्मः समुद्रस्य त्वावाकयाग्ने परिव्ययामसे पावको अस्मभ्यगं शिवो भव हिमस्य त्वा जरायुणाग्ने परिव्ययामसे पावको अस्मभ्यगं शिवो भव उपज्वन्नुपवेतसेवत्तरन्नदीष्वाम् अग्ने पित्तमपामसि मण्डूकिताभिरागैः सेमन्नो यज्ञं पावकवर्णकं शिवं कृधि पावका चितयन्त्या कृपा क्षामन्रुचौषसो न भानुना तूर्वन्नयामन्नेतदस्य नूरण आयो घृणे न तदृशा न अजरः अग्ने पावकरोचिषा मन्द्रया देव जिह्वया आदेवान् वक्ष्यक्षि च स नः पावकदी दिवोऽग्ने देवागं ह्यावः वयज्ञगं हविष्यनः अपामिदन्येनगं समुद्रस्य निवेशनम् अन्यन्ते अस्मत्तबन्धुहेतयः पावको अस्मभ्यगं शिवो भव नमस्ते हरसे शोचिषे नमस्ते अस्वर्चिषे अन्यन्ते अस्मत्तबन्धुहेतयः पावको अस्मभ्यगं शिवो भव नृषदे वडप्सुषुधे वट्वणसदे वट्बर्हिषदे वट्सुवर्विदे वट् ये देवा देवानां यज्ञियानां संवत्सरीरमुपभागमासते अहुतादो हविषो यज्ञे अस्मिन् स्वयंजुहोध्वं मधुनो घृतस्य ये देवा देवेष्वधिदेवत्वमायनये ब्रह्मण पुरयेतारो अस्य येभ्यो नत्ते भवते धाम किञ्चन न ते दिवो न पृथिव्या अधिस्नुषो प्राणदा अपानदा व्यानदाश्चक्षुर्दा वर्चोदावरिबोधाः अन्यन्ते अस्मत्तबन्धुहेतयः पावको अस्मभ्यगं शिवो भव अग्निस्तिग्मेन शोचिषायगं सद्विश्वन्यत्रिणम् अग्निर्नोपगं सते रयिं
सैनानीकेन सविदत्रो अस्मेष्टादेवागम् आयजिष्ठः स्वस्ति अदब्धो गोपा उदनः परस्वा अग्ने एज्जुमधुतरे वद्दिदीः य इमा विश्वा भुवनानि जुक्पदृशिर्होतानि शसादा पितानः स आशिषाद्रविणमिच्छमानः परमच्छदो वर आविवेश विश्वकर्मा मनसा यद्विहाया धाता विधाता परमोदसन्द्रग येषामिष्टानि समिषामदन्ति यत्र सप्तर्षीन् पर एकबाहो यो नः पिता जनिता यो विधाता यो नः सुतोऽभ्यासज्जजानात् यो देवानान्नामधा एक एव तगुं सम्प्रश्नं भुवनायञ्चन्याम् आयजन्तद्रविणगुं समस्पार्षयः पूर्वे जनितारो न भूनाम् असूर्तासूर्ता रजसो विमाने ये भूतानि समकृण्वन्निमानि न तं विदाथयैदं जजानान्यद्युष्माकम् अन्तरं भवाति निहारेण प्रावृता जल्प्या च सुदृपौक्षसाश्चरन्ति परो दिवापरेण पृथिव्या परो देवेभिरसुरैर्गुहायत् अज्ञस्वेद्गर्भं प्रथमन्दध्र आपो यत्र देवाः समगच्छन्त विश्वे तमिद्गर्भं प्रथमन्दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावध्येकमर्पितं यस्मिन्निदं विश्वं भुवनमधिष्ठितं विश्वकर्माख्यजनिष्ठदेवादिगन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनाम् अपाङ्गर्भं यदधात् पुरुत्रां चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नन्नमाने वेदन्तादृगं हन्त पूर्व आदित्या वा पृथिवी अप्रथेता विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्मात् सम्बाभ्यान्नमति सम्पदत्रैर्द्या वा पृथिवी जनयन् देव एकः यज्ञस्विदासीदधिष्ठानमारम्भणं कथमत्स्वित्किमासीत् यदि भूमिं जनयन् विश्वकर्मा विद्यामोर्नोन्महिना विश्वचक्षाः यज्ञस्विद्वनङ्कवुसवृक्षासीद्यतोऽद्या वा पृथिवीनिष्ठदक्षो अनीशिनो मनसा पृच्छते तद्यदध्यतिष्ठद् भुवनानि धारयन् या ते धामानि परमानि या ममाया मध्यमा विश्वकर्मन्नुते माम् शिक्षा सखिभ्यो हविषिस्वधावस्वयं यजस्वतनुवञ्जुषाणः वाचस्पतिं विश्वकर्माणमूतये मनोयुजं वाजे अद्याहुवेम स नो नेतिष्ठा हवनानि जोषते विश्वशम्भोरवसे साधुकर्मा विश्वकर्मणः हविषा वावृधानः स्वयं यजस्वतनुवञ्जुषाणः मुख्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु विश्वकर्मणः हविषावर्धनेन प्रातारमिन्द्रमकर्णोरवध्यं तस्मै विशस्समनमन्तपूर्वीरयमुग्रो विहव्यो यथा सत् समुद्राय वयुनाय सिन्धूनाम्बुदये नमः नदीनागं सर्वासां पित्रे जुहुता विश्वकर्मणे विश्वाहामर्जकं हविः उदेनमुत्तरान्नयाग्ने घृतेनाहुता राजस्पोषेण सकं स च प्रजया च धनेन च इन्द्रेमम्रधराङ्कृधे सजातानाम सत्वसी सवेनं वर्चसा स च देवेभ्यो भागधासत् यस्य कुर्मो हविर्गृहे तमग्ने वर्धया त्वम् अस्मै देवाधिप्रवन्नयं च ब्रह्मणस्पतिः उदुत्वा विश्वे देवाग्ने भरन्तु चित्तिभिः स नो भवति पदमसुप्रतीको विभावतुः पञ्चदिशो दैवेर्यज्ञमवन्तु देवीरपामतिं दुर्मतिं बाधमानाः आयस्पोषे यज्ञपतिमा भजन्तेः रायस्पोषे अधियज्ञो अस्तात् समिद्धे अग्नावधिवामहानः उक्तपत्रयीड्यो गृभीतस्तप्तं घर्मं परिगृह्याय यजन्त ऊर्जायत्यज्ञमसमन्तदेवादेव्याय धत्रेजोष्ठे देवश्रीश्रीमणा सुतवया परिगृह्य देवायज्ञमायन् सूर्यरश्मिर्हरिकेशपुरस्तात् सविता ज्योतिरुदयागम् अजस्रम्
तस्य पोषा प्रथमं याति देवः सम्पश्यन् विश्वा भुवनानि गोपाः देवादेवेभ्यो ध्वर्यन्तोऽस्तु पीतकं समित्रे समिता यजध्यै तुरीयो यज्ञो यत्र हव्यमेति ततः पावका आशिषो नोजुषन्ताम् इमान एष दिवो मध्यास्तापप्रिवान् रोदसी अन्तरिक्षम् स विश्वाचैरभिचष्टे घटाचैरन्तरावोर्वमपरञ्च केतुम् मुक्षा समुद्रो अरुणस्तु पर्णपूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहितप्रश्निरस्मात् विचक्रमे रजतपात्यन्तौ इन्द्रं विश्वाविवृधान् समुद्रव्यजसङ्गिरः रथीतमकं रथीनां वाजानाकं सत्पतिं पतिं सुम्नहार्यज्ञो देवाकम् आचवक्षते यक्षदग्निर्देवो देवाकम् आचवक्षते वाजस्य मा प्रसवेनोद्ग्राभेणोदग्रभीत् अथा सपत्नाकम् इन्द्रो मे निग्राभेणाधराकं मकः उद्ग्राभं च निग्राभं च ब्रह्मदेवा विवृधन् अथा सपत्नानिन्द्राग्नि मे विशोचीनान्व्यस्यताम् आशुशिशानो वृषभो न युध्नो घना घनः क्षोभनश्चर्षणीनां सङ्क्रन्दनो निमिषेकवीरां सतकं सेना अजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन धृष्णुना तदिन्द्रेण जयत तत्साध्वैधो नरैषुहस्तेन वृष्णा सैषुहस्तैः सनिषङ्गिभिर्वसि सग्रस्रष्टा सयुध इन्द्रो गणेन सकं सृष्टजित् सोमपाबाहु सद्भ्यूर्ध्वधन्वा प्रतिहिताभिरस्तात् बृहस्पते परिदीयार्थेन रक्षोहामित्रागम् अपाबाधमानः प्रभञ्जन् सेना प्रमृणो युधाजयन्नस्माकमेध्यपिता रथानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमजमप्रमृणन्तमोजसा इमगं स जाता अनुवीरयध्वम् इन्द्रकं सखायो नुसकं रभध्वम् बलविज्ञाय सविरप्रवीरसास्वान् वाजी समान उग्रः अभिवीरो अभिसत्वा सहोजा चैत्रमिन्द्र प्रथमातिष्ठ कोविदे अभिगोत्राणि सहसागाहमानः अदायो वीरः शतमन्युरिन्द्रः दुश्यवनप्रतनाषाढयुध्योऽस्माकं सेनावतु प्रयुत्सो इन्द्रासान्नेता बृहस्पतिः दक्षिणा यज्ञः पुरयेत सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं सर्ध उग्र महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्थात् अस्माकमिन्द्रः समृतेषु ध्वजेषु अस्माकं यायुषवस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्तु अस्मानुदेवावताहवेषु उद्धर्षयमघवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसीम् उद्रद्रान् वाजिनां वाजिनान्युत्रथानां जयदामेतु घोषः उपप्रेत जयदानरस्थिरावः सन्तु बाहवः द्रोवस्तर्म यच्छत्वना दृश्या यथा तथा अवदृष्टा परापदशरव्ये ब्रह्मसकुंसितां गच्छामित्रान् प्रविशमीषां कञ्चनोच्छिषाम् अन्मानि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पदन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतो
प्राचीमनः प्रतिसम्प्रेहि विद्वानग्नेरग्रे पुरो अग्निर्भवेह विश्वा आसादिद्यानो विभायोर्जन्नो देहि द्विपदे चतुष्पदे प्रमध्वमग्निदानागमुख्यकं हस्तेषु बिभ्रतः इव पृष्ठकं सुवर्गत्वा मिश्रा देवेभिराध्वम् शिव्या अहमुदन्तरिक्षमारोहमन्तरिक्षात् दिवमारोहम् इवो नागस्य पृष्ठात् सुवर्ज्योतिरकामहम् सुवर्यन्तो नापेक्षन्त आद्यागं रोहन्ति रोदसी यज्ञं ये विश्वतोधारकं सुविद्वागं सोविते निरे अग्ने प्रेहि प्रथमो देवयता रक्षर्देवानामुतमध्यानां प्रियक्षमाणां मृगवित्तजोषा स्वर्यन्तो यजमाना स्वस्ति नाक्तोषा सा समनसा विरूपे स्थापयेते शिशुमेककं समीचे या वाक्षामारुक्मोऽन्तर्विभाति एवाग्निन्धारयन्द्रविनोदाः अग्ने सहस्राक्षसतमोर्ध्वं सतन्ते प्राणाः सहस्रमपानाः अगं सहस्रस्य राजीशिषे तस्मै ते विधेम वाजाय स्वाहा सुवर्णोऽसि गरुत्मान् पृथिव्यागं सीता पृष्ठे पृथिव्या सीदभासान्तरिक्षमावृणा ज्योतिषादिवमुत्तभान तेजसादिशमुद्रुगं आदिक्वानप्रतीकपुरस्तादग्ने स्वायोनिमासीद साध्या अस्मिन् सधस्से अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदता प्रेद्धो अग्ने दीदिः पुरो नोजस्रया सूर्याय विद्धा आगुंसस्वन्त उपयन्ति वाजाः विधेमदे परमे जन्मन्नग्ने विधेमस्तोमैरपरे सधस्से यस्माद्योनेरुदारिधाय चेतं व्रत्वे हविगुंसि विहुरे समिद्धे आगुंसवितुर्वरेण्यस्य चित्रामाहं वृणे सुमतिं विश्वजन्यां यामस्य कन्वो दुहत्प्रवीणां सहस्रधारां पयसा महीङ्गां सप्तते अग्ने समिधः सप्तजिह्वा सप्तऋषयः सप्तधामप्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयोनिरावृणस्वा घृतेन ईदृङ्चान्यादृङ्चैतादृङ्च प्रतिदृङ्च नितश्च संमितश्च सबराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्मागश्च सत्यश्च तपाश्चाद्यगमहाः ऋतचिच्च सत्यचिच्च सेनदिच्च सुसेनश्चाञ्चमित्रश्च दूरे अमित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधर्ता च विधारयः ईदृक्षा स एतादृक्षा स ऊष्णा सदृक्षा स प्रतिसदृक्षा स एतना निदासश्च संमिदासश्च न ऊतये स भरसो मरुतो यज्ञे अस्मिन्निन्द्रं दैवीर्विशो मरुतोऽनुवर्त्मानः यथेन्द्रं दैवीर्विशो मरुतोऽनुवर्त्मान एवमिमं यजमानं दैवीश्च दिशो मानुषीश्च अनुवर्त्मानो भवन्तु। मांगल्यं तन्तुनानेन मम जीवितहेतुना कंठे बध्नामि सुभगे त्वं जीव सदा सतम। हम सभी देख रहे हैं अम्मावारी और स्वामीवारी के नित्य कल्याणोत्सव को। अभी उससे पूर्व में बहुत सारी विधियों को हमने देखा कि मांगल्य धारण, रक्षाबंधन, वरुण देवता, विश्वक्सेन, इन सभी की आराधना की गई। बहुत ही शुभ संदर्भ में हम भगवान के नित्य कल्याणोत्सव को देख पा रहे हैं।
भगवान विष्णु स्वयं तो मंगलकारी हैं ही, और उनके विवाहोत्सव कल्याणोत्सव का दर्शन, श्रवण और इसमें सहभागिता जीवन में मंगलकारी मानी जाती है। अखिलांड कोटि ब्रह्मांड के नायक स्वामी वेंकटेश्वर तथा अम्मावारी का ये कल्याणोत्सव, विवाहोत्सव को हम साक्षीभूत होकर के देख रहे हैं, जो कि इसका बहुत ही नित्य कल्याणोत्सव का महत्व ही एक अपने आप में जीवन में महत्वपूर्ण एक बदलाव लाता है। लक्ष्मी नारायण का मिलन समृद्धि का प्रतीक है। श्री सूक्त में महालक्ष्मी को समस्त ऐश्वर्यों की, सौभाग्य और समृद्धि की अधिष्ठात्री देवी कहा गया है। हिरण्यवर्णाम हरिणीम सुवर्णरजस्रजाम। जब भगवान श्रीनिवास और पद्मावती यानी लक्ष्मी स्वरूपा का कल्याण स्मरण किया जाता है, तब भक्तों के जीवन में धर्म, अर्थ, काम, मोक्ष, पुरुषार्थ चतुष्टय की प्राप्ति का मार्ग क्या हो जाता है? प्रशस्त हो जाता है। कल्याण उत्सव के दर्शन से विवाह एवं गृहस्थ जीवन के समस्त जो दोष हैं वो दूर हो जाते हैं। वैष्णव परंपरा में विश्वास है कि भगवान के दिव्य विवाह का दर्शन करने से विवाह में आने वाली बाधाएं दूर हो जाती हैं, दाम्पत्य जीवन में सौहार्द बढ़ जाता है और परिवार में शांति, समृद्धि आती है, संतान एवं कुल की उन्नति होती, दिनोदिन होती है। इसलिए अनेक भक्त विवाह सिद्धि और गृहस्थ सौख्य के लिए कल्याणोत्सव, जो कि तिरचानूर में माता का, पद्मावती माता का होता है, उसमें नित्य कल्याणोत्सव के संदर्भ में सहभागिता ग्रहण करते हैं। ये हमारे धर्मार्थ काम मोक्षाणाम सद्या सिद्धिर्भवे नहा। नित्य कल्याणोत्सव को देखने मात्र से हमारे समस्त पाप, ताप, संताप सदैव के लिए दूर हो जाते हैं। भागवत पुराण में भगवान के अवतारों की लीलाओं के विषय में कहा गया है, श्रृण्वताम स्वकथा कृष्ण पुण्य श्रवण कीर्तनः। भगवान की कथाओं का श्रवण और कीर्तन स्वयं पुण्य प्रदान करने वाला है। अतः भगवान श्री वेंकटेश्वर और पद्मावती विवाह कथा का श्रवण भी पुण्यदायक माना जाता है। वक्ष्यन्ति वेदागनीगन्ति कर्णं प्रियगुं सखायं वरिषस्वजानां योषे वसिंते विददाति धन्वञ्ज्या इयगुं समने पारयन्ति ते आचरन्ति समने वयोषा मातेव पुत्रं बिभृतामुपस्थे अपशत्रूणे विद्यतागुं संविधाने आत्मीमे विस्फुरन्ति अमित्राणे बह्वीनां पिता बहुरस्य पुत्रश्चिश्चा गृणोति समनावगत्या इषुधिः शङ्काः प्रतनाश्च सर्वाः पृष्ठे निनद्धो जयति प्रसूतः रथे तिष्ठन्नयति वाजिनः पुरो यत्र यत्र कामयते सुषारथिः अभीषूणां महिमानं वनाय दमनः पश्चादनुयच्छन्ति रश्मयः तीव्रान् घोषान् कृण्वते वृषभानयो स्वारथेभिः सह वाजयन्तः वक्रामन्तः प्रपदैरमित्रान् क्षिणन्ति शत्रुघ्नं रणभव्ययन्तः रथवाहनगं हविरस्य नाम यत्रायुधन्निहितमस्य वर्मा तत्र रथमुपशक्मगं सदेम विश्वाहा वयगं सुमनस्य मानाः स्वादुषगं सदः पितरो वयोधाः कृच्छ्रे श्रितशक्तिवन्तो गभीराः चित्रसेनायुषुबलामृद्धा सतो वीरावुरवो व्रातसाहाः ब्राह्मणाः पितरः सोम्यासः शिवेनोऽद्या वा पृथिवी अनेहसा पूषाणः पातु दुरिता दत्ता वृधो रक्षामाकीर्णो अघशकं स ईशताम् सुपर्णं वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धा पतति प्रसूता यत्र नरः सञ्च विचद्रवन्ति तत्रास्मभ्यमिषवः शर्म यगं सल्न चेते परिवृङ्धिनो स्मा भवतु नस्तनूः सोमो अधिब्रवीतु नोदितिः शर्म यच्छतु आजङ्घन्ति सान्वेषाञ्च घनागम् उपजिघ्न
अपश्वाजनि प्रचेतस्वान् समत्सु चोदयाम् अहिरिव भोगैः पर्येति बाहुञ्जाया हेतिं परिबाधमानः अस्तघ्नो विश्वावयुनानि विद्वान् पुमान् पुमागुंसम् परिपातु विश्वतः वनस्पते वीड्वङ्गो हि भूया अस्मत्सखा प्रतरणः सुवीरः गोभिः सन्नद्धो असि वीडयस्वास्थाता ते जयतु जेत्वानि दिव पृथिव्याः पर्योज उद्धृतं वनस्पतिभ्यः पर्याभृतगुंसः अपामोज्मानं परिगोभिरावृतमिन्द्रस्य वज्रगं हविषा रथंयजाम् इन्द्रस्य वज्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः सेवान्नो हव्यदातिञ्जुषानो देवरथ प्रतिहव्यागृभाय उपश्वासय पृथिवीमुदद्यां पुरुत्रा ते मनुताम् इष्ठितं जगते सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयः अपसेधशत्रूणे आक्रन्दय बलमोजो न आधानिष्टनिः दुरिता बाधमानः अपप्रोसदुन्दुभे दुच्छुनागम् इद इन्द्रस्य मुष्टिरसि वीडयस्व आमूरज प्रत्यावर्तयेमाः केतुमद्दुन्दुभिर्वावदीति समस्ववर्णाश्चरन्ति नो नरोऽस्माकमिन्द्ररथिनो जयन्तो यदक्रन्दः प्रथमं जायमानमुद्यन् समुद्रादुत वा पुरीशात् सेनस्य अक्षाहरिणस्य बाहू उपस्तुत्यं महि जातन्ते अर्वन् यमेन दत्तं तेन वायुनगिन्द्रेण प्रथमो अध्यतिष्ठत् गन्धर्वो अस्य रसनाम गृह्णात् सूरादस्वं वसवो निरदष्टा आसीयमो अस्यादित्यो अर्वन्नसि त्रितो गुह्येन व्रतेन आसि सोमेन समया विपृक्त आहुस्ते त्रीणि दिवि बन्धनानि त्रीणि द आहुर्दिवि बन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे उतेव मे वरुणश्चान्स्यर्वन् यत्राद आहुः परमं जनित्रम् इमा देवाजिन्नवमार्जनानि इमा सभानाम् सनितुर्निधानाम् अत्रा ते भद्रारसना अवस्य ऋतस्य या अभिरक्षन्ति गोपाः आत्मानं ते मनसा राधजानामवोदिवा पदयन्तं पतङ्गं शिरो अवश्यं पथिभिः सुगेभिररेणुभिर्जेहमानं वदत्रे अत्रा ते रूपमुत्तममवश्यं जिगीषमाणमिष आपदे गोः यदा ते मर्तो अनुभोगमानडादिग्रसिष्ठ ओषधीरचीकः अनुत्वा रथो अनुमर्यो अर्वन्ननुगावो नु भगः कनीनाम् अनुव्रातादस्तव सख्यमीयुरुणुदेवाममिरे वीत्यन्ते हिरण्यशृङ्गो यो अस्य पादा मनोजवा अवर इन्द्र आसीत् एवायुधस्य विरध्यमायन यो अर्वन्तं प्रथमो अध्यतिष्ठत् ईर्मान्तास शिलिकमध्यमासस्सकं सूरनासो दिव्यासो अत्याह गुंसा इव श्रेणिशो यदन्ते यदाक्षिषुर्दिव्यमज्ममस्वाहा तव शरीरं वदयिष्वर्वन्तव चित्तं वादैवध्रजीमान् तव शृङ्गानि विष्ठिता पुरुत्रारण्येषु जर्भुराणाचरन्ते उपप्रागाच्छसनं वाज्यर्वादे भद्री च मनसाधिध्यानः अजः पुरो नीयतेनाभिरस्यानुपश्चात् कवयो यन्ति रेभाः उपप्रागात् परमय्यत्सधः समर्भागम् अच्छा पितरं मातरं च अद्या देवाञ्जुष्टतमो हि गम्या अथाशास्ते तासु शेवार्याणि मानो मित्रो वरुणो अर्ध्यमायुरिन्द्रर्भुक्षामृतः परिख्यन् यद्वाचिनो देवजातस्य सप्ते प्रवक्ष्यामो विदधे वीर्याणि यन्निर्निजारेक्नसा प्रावृतस्य प्रातिङ्गृभीतां मुखतो नयन्ति सुप्राङ्गजो मेम्यद्विश्वरूप इन्द्रापोष्णो प्रियमप्येति पाथः एष छागः पुरो अश्वेन वाजिना पोष्णो भागो नीयते विश्वदेव्या
अभिप्रियं यत्पुरोडा समर्वता त्वष्टेदेन सौश्रवसाय जिन्मति यद्भविष्यमृतसो देवयानन्त्रन्मानुषा पर्यस्वन्नयन्ति अत्रापोष्णप्रथमो भागयेति यज्ञं देवेभ्यः प्रतिवेदयन्नजः होताद्भर्जुरावयाग्निमिन्धो ग्रावग्राभ उत सग्रस्तासु विप्रः तेन यज्ञेन स्वरङ्कृतेन स्विष्टेन वक्षना आपृणध्वम् योपव्रस्का उत ये योपवाहाश्चशालन्ये अश्वयोपाय तक्षति ये चार्वदेवजनकं सम्भरञ्च्युतो तेषामभिगोर्तिर्नयिन्वतो उपप्रागात् सुमन्मेधा इमन्वदेवानामासा उपवीतपृष्ठः अन्वेनं विप्राऋषयो मदन्ति देवानां पुष्टे चग्रुमासु बन्धुं यद्वाजिनो दामदन्दानमर्वतो यासीर्षण्यारसनारज्जुरस्य यद्वाघास्य प्रभृतमास्ये तृणकं सर्वादाते अपि देवेष्वस्तु यदस्वस्य क्रविशो मक्षिकास यद्वास्वरौ स्वधितौ रिप्तमस्ति यद्धस्तयोः समितुर्यन्नखेषु सर्वादाते अपि देवेष्वस्तु यदुवध्यमुदरस्य भवादि य आमस्य क्रविशो गन्धो अस्ति सुकृतादच्छमितारः कृण्वन्तु तमेधकं श्रुतपाकं पचन्तु यत्ते गात्रादग्निना वच्यमानादभिशूलं निहतस्यावधावति मा दद्भूम्यामाश्रिषन्मातृणेषु देवेभ्यस्तदुषद्भ्यरातमस्तु ये वाजिनं परिपश्यन्ति पक्वं य ईमाहुस्सुरभिर्निर्हरेति ये चार्वतो मागुंसभिक्षाम् उपासत उतो तेषामभिगोर्तिर्नयिन्वतो यन्नीक्षणं मागस्वजन्या उखायाया पात्राणि योष्ण आसेचनानि ओष्मन्या विधानाचरोणामङ्काः सोना परिभूषञ्च स्वं निक्रमणं निषदनं विवर्तनं यच्च पट्भिः समर्वतः यच्च पपौ यच्च घासिं घाससर्वादाते अपि देवेष्वस्तु मा त्वाग्निर्ध्वनैर्धूमगन्धिर्मोघा भ्राजञ्च भिविक्तजघ्रे इष्टं वीतमभिगोर्तं वषट्कृतं तन्देवास प्रतिगृह्णञ्च स्वं यदश्वायवास उपसृणञ्च धीवासं या हिरण्यान्यस्मै सन्दानमर्वन्तं वड्वीशं प्रिया देवेष्वायामयन्ति यत्ते सादे महसा सुकृतस्य पार्ष्णया वा कषया वा तुतोदा चेवता हविषोद्भरेषु सर्वादाते ब्रह्मणा सूदयामि ततस्त्रिकं सद्वाजिनो देवबन्धोर्वङ्क्रीरस्वस्य स्वधितिः समेति अच्छिद्रागात्रा वयुना कृणोत परस्पररणुघुष्या विशस्ता एकस्तष्टुरस्वस्या विशस्ताद्वायन्तारा भवदस्तसर्तुः याते गात्राणां तथा गुणोमितापिण्डानां रजुहम्यग्नौ आत्वादपदे प्रिय आत्माभियन्तं मा स्वधितिस्तनुव आदिष्ठिपद्ये मादे गृह्णुरविशस्तादिहाय छिद्रागात्राण्यसिनामिथोगः न वावुवेतन्म्रियसे नरिष्यसि देवागुमिदेशि पशिभिः सुगेभिः हरिते युञ्जा पृषतीयभूतां पास्थाद्वाजी धुरिरासभस्यां सुगव्यन्नो वाजी स्वस्वियं पुंसपुत्रागुमुत विश्वा उषगुं रयिं अनागास्त्वन्नो अदितिकृणोतु क्षत्रन्नो अश्वावनतां हविष्माने अग्ना विष्णु सुजोषसेमा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे
ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानः च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे जैष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जयमा च मे महिमा च मे हरिमा च मे पृथिमा च मे वर्ष्मा च मे द्राघुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च श्रेयोपसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्माकस्तेजस्वानातपक्यस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमान कल्याणः అలివేణిని పెళ్ళాడవయా అలివేణిని పెళ్ళాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెళ్ళాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెళ్ళాడవయా
మాటాయా అలివేణిని పెండ్లాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెండ్లాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పెండ్లాడవయా. అలివేణిని పెండ్లాడవయా అలివేణిని పెండ్లాడవయా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे ऋषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्च मे सोनृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिज्यं च मे
रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे कोयवाश्च मेऽन्नञ्च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्टवच्चञ्च मे कृष्टवच्चञ्च मे ग्राम्याश्च मे बसव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे श्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मम उपागुंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुदुग्रहाश्च मेतिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पाष्णीवतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मोपरवाश्च मे धिजवने च मे द्रोणकलशश्च मे वायव्यानि च मे बोधभृच्च म आधवनीयश्च म आग्नीध्रं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडासाश्च मे पचताश्च मे वभृच्छश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्परेरङ्गुलयोदिशश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेतां पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। ఆ
సుదతి ఆడగా కలకల నవ్వి కాంతుడు అలముచు సారెకు ఆకి పెనగగా అలముచు సారెకు ఆకి పెనగగా వలపుల చెమటలు వడిసి నితడు ఎంత వేడుకలో అలముచు సారెకు ఆకి పెనగగా వలపుల చెమటలు వడిసి నితడు ఎంత వేడుకలో ఇద్దరివి ఎంత వేడుకలో బంతిని కన్నుల పండుగలాయ ఎంత వేడుకలో ఇద్దరివి ఎంత వేడుకలో బొమ్మ సంకెనలు కొలచి చూపగా నమ్మికలిచ్చి నాయకుడు బొమ్మ సంకెనలు కొలచి చూపగా నమ్మికలిచ్చి నాయకుడు తమ్ముల మాకి ఉదమున నడుగగా తమ్ముల మాకి ఉదమున నడుగగా అమ్ముక చిత్తము కరగి నితడు ఎంత వేడుకలో తమ్ముల మాకి ఉదమున నడుగగా అమ్ముక చిత్తము కరగి నితడు ఎంత వేడుకలో ఇద్దరివి ఎంత వేడుకలో బంతిని కన్నుల పండుగలాయ ఎంత వేడుకలో ఇద్దరివి ఎంత వేడుకలో
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ